पूज्याय राघवेन्द्राय सत्यधर्मरताय च भजतां कल्पवृक्षाय नमतां कामधेनवे आपादमूलिपर्यन्तं गुरूणामाकृतिं स्मरेन् तेन विघ्नाः प्रणश्यन्ति सिद्धन्ति च मनोरथाः ध्रुवाधान्तर्वे वैष्णवेन्दीवरेन्द्रवे श्रीराघवेन्द्रगुरुवे नमो अत्यन्तदयालवे ओं श्रीराघवेन्द्राय नमः ओं श्रीराघवेन्द्राय नमः ओं श्रीराघवेन्द्राय नमः ध्रुवाधान्तर्वे वैष्णवेन्दीवरेन्दवे श्रीराघवेन्द्रगुरुवे नमो अत्यन्तदयालवे मूकोऽप्यत्प्रसादेन मुकुन्दशयनायते राजराजायते रिक्तो राघवेन्द्रं तमाश्रये गुरुश्रीराघवेन्द्रार्य त्वामहं चरणं गतः आयुरारोग्यैश्वर्यं दत्त्वा दत्तरक्षक्षमां गुरुश्रीराघवेन्द्रार्य त्वामहं चरणं गतः ज्ञानभक्तिं च वैराग्यं दत्त्वा दत्त्वरक्षक्षमाम् ॐ श्रीराघवेन्द्राय नमः।